इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। केन्द्रीय मन्त्रिणा अश्विनी वैष्णवेन कथितं यत् सर्वकारः माइक्रोसॉफ्ट समवायेन सह सम्पर्के वर्तते, समस्यां निराकर्तुं प्रयासाः जायमानाः सन्ति। नीट यूजी प्रवेश परीक्षायाः प्रश्नपत्र प्रवञ्चनायां केन्द्रीयान्वेषणाभिकरणेन ह्यः अखिल भारतीय आयुर्विज्ञान संस्थान पटना इत्यस्य 4 छात्राः निगडिताः। सर्वकारेण आगामि सप्ताहात् प्रारभ्यमाणे संसदः प्रावृट् सत्रे आपदा प्रबंध विधौ संशोधनेन सह 6 नूतन विधेयकाः प्रस्तोष्यन्ते। युव प्रकरण क्रीडा मन्त्री मनसुख मंडाविया इत्येषः अद्य खेलो इंडिया टैलेंट आइडेंटिफिकेशन इत्यस्याभियानस्य द्वितीय चरणस्य उद्घाटनम् अकरोत्। अपि च महिलानां 20-20 एशिया चषक क्रिकेट स्पर्धायां गतविजेता भारतदेशः पाकिस्तान विरुद्धं स्वीयाभियानस्य आरम्भम् अद्य सायं श्रीलङ्कादेशस्य दाम्बूला नगरे करिष्यति। अथ वार्ताः विशदीकृत्य। माइक्रोसॉफ्ट सॉफ्टवेयर इत्यस्मिन् विकृतिकारणात् विश्वस्मिन्नपि विश्वे लक्षाधिकाः जनाः प्रभाविताः समभवन्। अनेन कारणेन उद्योगकार्येषु, बैंकिंग सेवासु सहैव अन्ताराष्ट्रिय विमानसेवासु च बाधाः सञ्जायन्ते। भारते इंडिगो, अकासा, स्पाइसजेट इत्येतेषां कार्याणि अशेषे हि देशे प्रभावितानि। इयं समस्या वस्तुतः अमेरिकास्थे साइबर सुरक्षा प्रदाता क्राउड स्ट्राइक इत्यनेन सम्बन्धिता अस्ति। समवायेन कथितं यत् तेषाम् अभियान्त्रिकाः समस्यायाः निराकरणार्थं सक्रियरूपेण कार्यरताः सन्ति। केन्द्रीय मन्त्रिणा अश्विनी वैष्णवेन कथितं यत् सर्वकारः माइक्रोसॉफ्ट समवायेन सह सम्पर्के वर्तते, समस्यां निराकर्तुं प्रयासाः जायमानाः सन्ति। नीट यूजी प्रवेश परीक्षायाः प्रश्नपत्र प्रवञ्चनायां केन्द्रीयान्वेषणाभिकरणेन ह्यः अखिल भारतीय आयुर्विज्ञान संस्थान पटना इत्यस्य 4 छात्राः निगडिताः। एम्स पटनायाः कार्यकारी निदेशकः डॉक्टर जी.के. पालः अवोचत् यत् ये छात्राः निगडिताः ते MBBS पाठ्यक्रमस्य द्वितीय-तृतीय वर्षयोः छात्राः सन्ति। तेनोदीरितं यत् केन्द्रीयान्वेषणाभिकरणेन निगडितछात्राणां संगणकयन्त्राण्यपि स्वायत्तीकृतानि। एतैः छात्रैः सह केन्द्रीयान्वेषणाभिकरणस्य परिपृच्छा विहिता। सर्वकारेण आगामि सप्ताहात् प्रारभ्यमाणे संसदः प्रावृट् सत्रे आपदा प्रबंध विधौ संशोधनेन सह 6 नूतन विधेयकाः प्रस्तोष्यन्ते। वित्त विधेयकमतिरिच्य सर्वकारेण नागरिकोड्डयन क्षेत्रे व्यापारे सौकर्यार्थं भारतीय वायुयान विधेयकः 24-2000 सूचीबद्धो कृतः। संसदः प्रावृट् सत्रं जुलाई मासस्य 22 दिनाङ्कादारभ्य अगस्त मासस्य 12 दिनाङ्कं यावत् प्रचलिष्यति। वित्तमन्त्री निर्मला सीतारमण इत्येषा जुलाई मासस्य 23 दिनाङ्के केन्द्रीय आयव्ययकं प्रकाशयिष्यति। युव प्रकरण क्रीडामन्त्री मनसुख मंडाविया इत्येषः अद्य खेलो इंडिया टैलेंट आइडेंटिफिकेशन इत्यस्याभियानस्य द्वितीय चरणस्य उद्घाटनम् अकरोत्। अनेन नूतनाः क्रीडकाः अत्याधुनिक प्रविधिना अन्विष्य परिपोषयिष्यन्ते। अस्याभियानस्य उद्देश्यं तावत् प्रातिभ्यम् अन्विष्य अग्रे नयनम् इत्यस्ति। अवसरेऽस्मिन् प्रवदता श्री मंडाविया इत्यमुना प्रोदीरितं यत् कीर्ति परियोजनायाः उद्देश्यं नगरेषु, ग्रामेषु, आदिवासी क्षेत्रेषु च क्रीडा प्रतिभानाम् अन्वेषणं वर्तते। सः सबलं प्रत्यपादयत् यत् नरेन्द्र मोदी सर्वकारस्य तृतीय कार्यकालस्य आदिमशत दिवसेषु 1 लक्षाधिकाः क्रीडा प्रतिभागिनः अन्वेषयिष्यन्ते। बांग्लादेशे आरक्षण संबद्ध विरोध प्रदर्शने मृतकानां संख्या समेध्य 49 यावत् समभवत्। वार्ताहरानुसारं प्राशासनिक वृत्त्यवसरेषु आरक्षण प्रणाल्यां परिष्करणपराम् अभियाचनामालक्ष्य छात्रैः विरोध प्रदर्शनं समाचरितम् आसीत्। अत्रान्तरे ढाकास्थितेन भारतीय उच्चायोगेन भारतीय नागरिकाः गृहे एव अवस्थातुं परामर्शिताः।
विदेशमन्त्रालयेन सामाजिकान्तर्जालिक सन्देशमाध्यमेन बांग्लादेशे स्थिताः भारतीय नागरिकाः भारतीय उच्चायोगस्य निर्देशान् अनुकर्तुं सम्प्रार्थिताः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना मन की बात इति कार्यक्रमस्य आगामी संस्करणस्य कृते प्राप्तानां सन्देशानां विषये प्रसन्नता प्रकटीकृता। अस्य कार्यक्रमस्य प्रसारणम् अस्मिन् मासे 28 दिनाङ्के भविष्यति। अद्य एकस्मिन् सामाजिकान्तर्जालीय सन्देशमाध्यमेन श्रीमोदी अवदत् यत् आगामी मन की बात कार्यक्रमाय अनेकानि सन्देशानि आगतानि। प्रधानमन्त्रिणा उक्तं यत् विशेषतः युवानः समाजे परिवर्तनम् आलक्ष्य ऐक्यप्रयत्नान् प्रकाशयन्ति इति दृष्ट्वा सः प्रसन्नताम् अनुभवति। श्रीमोदी जनान् आग्रहं कृतवान् यत् ते MyGov नमो ऐप इत्यत्र स्वीय विचारान् सम्प्रेषयन्तु अथवा 1800117800 इत्यत्र स्वीय सन्देशं समङ्कित्वा प्रेषयन्तु। घातकशस्त्राणाम् आपूर्ति सम्बद्धे खालिस्तानी आतंकवादी लखबीर सिंह सिद्धू लांडा इत्येषः निगडितः। मध्यप्रदेशस्य बदवानी मण्डलस्य निवासी बलजीत सिंहः ह्यः NIA इत्यनेन गृहीतः। NIA इति अभिकरणानुसारं बलजीत सिंहः पञ्जाबे लाण्डायाः सहयोगिषु एकः प्रमुखः शस्त्रापूर्तिकर्ता आसीत्। एतानि शस्त्राणि व्यापारिभ्यः प्रदानार्थम् उत्पीडनार्थम् आतंकवादसम्बद्धानि कार्याणि सम्पादनाय च प्रयुक्तानि आसन्। राजस्थान अभियानं सूक्ष्म लघु मध्यमोद्योगस्य केन्द्रीय मन्त्री जीतनराम मांझिना इत्येषः महिलानाम् उद्यमे एवं स्वव्यवसाय क्षेत्रे अग्रे आगन्तुं समाह्वानं कृतवान्। अद्य जयपुर नगरस्य राजस्थान अन्ताराष्ट्रिय केन्द्रे आयोजितस्य प्रथमस्य यशस्विनी जागरूकता अभियानस्य उद्घाटनं कुर्वन् सः अवदत् यत् महिला उद्यमिनां सहायतां प्रदातुं प्रवर्धनं च उद्दिश्य अस्य अभियानस्य आरम्भः कृतः अस्ति। मांझी महोदयेन विभिन्नानाम् उद्योगानां समूहानां निर्माणे बलं दत्तं तथा च सूक्ष्म लघु मध्यमोद्योग सदृशैव एतेषां समूहानां कृते बैंक वित्तप्रदानस्य आह्वानं कृतम्। MSME राज्यमन्त्री शोभा करन्दलाजे स्वसंबोधने अवदत् यत् महिला उद्यमिनः प्रवर्धयितुं सर्वकारः अनेकानि योजनानि चालयति। सा अवदत् यत् आर्थिकरूपेण समर्थाः भूत्वा एव स्त्रियः आत्मनिर्भरताम् आत्मविश्वासं च प्राप्तुं शक्नुवन्ति। अस्मिन् कार्यक्रमे 600तोऽप्यधिकाः महिला उद्यमिनः स्वसहायता समूहस्य सदस्याः सूक्ष्म अनौपचारिक उद्यमिनः शिल्पिनः भावि महिला उद्यमिनः च भागं गृह्णन्ति। महिलानां 20x20 एशिया चषक क्रिकेट स्पर्धायां गतविजेता भारतदेशः पाकिस्तान विरुद्धं स्वीयाभियानस्य आरम्भम् अद्य प्रतियोगितायाः उद्घाटनदिने श्रीलङ्कादेशस्य दाम्बुला नगरे करिष्यति। टेनिस क्रीडायां स्वीडिश ओपन क्रीडायाः पुरुष एकल प्रागुपान्त्यचक्रीय क्रीडायां राफेल नडाल अर्जेंटीना देशस्य मारियानो नावोन इत्यनयोः मध्ये क्रीडा सम्प्रति प्रचलति। नडालः ब्रिटेनस्य कैमरून नोरी इत्यस्मै 6-4 इत्यङ्कान्तरालैः सुलभविजयं पञ्जीकृत्य प्रागुपान्त्यचक्रीय क्रीडायां प्रविष्टवान्। एकवारं पुनः मुख्यवार्ताः। केन्द्रीय मन्त्रिणा अश्विनी वैष्णवेन कथितं यत् सर्वकारः माइक्रोसॉफ्ट समवायेन सह सम्पर्के वर्तते, समस्यां दूरीकर्तुं प्रयासाः जायमानाः सन्ति। नीट यूजी प्रवेश परीक्षायाः प्रश्नपत्र प्रवञ्चनायां केन्द्रीयान्वेषणाभिकरणेन ह्यः अखिल भारतीय आयुर्विज्ञान संस्थान पटना इत्यस्य 4 छात्राः निगडिताः। इति वार्ताः।